नमस्ते प्रिय प्रेक्षकाः। भारतराष्ट्रे अतीतस्फोटनपरम्परायाः आसूत्रणं गूढालोचना च तुर्कीराष्ट्रे आसीत् इति वृत्तान्तं NIA सङ्घेभ्यः ज्ञायते। अयोध्यादेवालयम् अन्तर्भाव्य इतरनगरेषु अपि स्फोटनं कृत्वा ऑपरेशन् सिन्दूर् इति भारतसैन्यस्य प्रक्रमस्य प्रत्युत्तरं करणीयमिति पद्धतिरेव तुर्कीराष्ट्रे कृता आसीत्। डिसेम्बर् मासस्य 6 दिने बाबरी मस्जिद् ध्वंसितस्य वार्षिकदिने एव चतुर्नगराणि एव भीकराणां लक्ष्यानि आसन्। एतदर्थम् 8 आतङ्कवादिनः नियुक्तवन्तश्च। येषु एकः चेङ्गोट्टादेशे समापन्न स्फोटने छिन्नभिन्नः डॉक्टर उमर नबी। इतरान् रक्षपुरुषाः अगृह्णन् च। उग्रस्फोटनार्थं 30 कार् यानानि आतङ्कवादिनः सम्पादितवन्तश्च। केरळराज्ये देवालयभूमेः वर्धितरूपेण अतिक्रमं हेतुना देवालयभूमेः विस्तृतिम् 8 भागम् ऊनत्वं प्राप्तमिति विधानसभायाः प्रादेशिक फण्ड् अकौण्ट् सङ्घः। विषयस्मिन् मलबार् देवस्वं सङ्घः अनास्थां प्रकटयति इति च सङ्घः प्रास्थौत्। 87% भूमिः अधिक्रान्ता एव वर्तते। 93,624 एकर् भूमयः विनष्टाः इति प्रादेशिक फण्ड् अकौण्ट् सङ्घः न्यवेदयत्। मलबार् क्षेत्रसङ्घस्य अधीने वर्तमानानां 41,300 देवालयानाम् अधीनेषु 3,112.20 एकर् भूमयः एव अधुना वर्तन्ते। धन्यवादः।